शान्दाकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैगनाथम् ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः नमः ॐ विष्णवी नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः श्रीधराय नमः ॐ हृषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ केशवाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ हृषीकेशाय नमः ॐ पद्मनाभाय नमः दामोदराय नमः ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः य नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः श्रीधराय नमः ॐ हृषीकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ केशवाय नमः ॐ माधवाय नम ॐ गोविन्दाय नमः ॐ विष्णवे नम ॐ मधुसूदनाय नमः त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ हृषिकेशाय नमः ॐ पद्मनाभाय नमः दामोदराय नमः ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः श्रीधराय नम ॐ हृषिकेशाय नमः पद्मनाभाय नमः ॐ दामोदराय नमः ॐ केशवाय नमः यणाय नम ॐ माधवाय नम ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ हृषीकेशाय नमः ॐ पद्मनाभाय नमः दामोदराय नमः ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः श्रीधराय नम ॐ हृषीकेशाय नमः पद्मनाभाय नमः ॐ दामोदराय नमः ॐ केशवाय नमः ारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ हृषीकेशाय नमः ॐ पद्मनाभाय नमः दामोदराय नमः ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः य नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः श्रीधराय नमः ॐ हृषीकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ केशवाय नमः ॐ माधवाय नम ॐ गोविन्दाय नमः ॐ विष्णवे नम ॐ मधुसूदनाय नमः त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ हृषकेशाय नमः ॐ पद्मनाभाय नमः दामोदराय नमः ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः नमः ॐ विष्णवे मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ हृषीकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ केशवाय नमः य माधवाय नम ॐ गोविन्दाय नमः ॐ विष्णवी नम ॐ मधुसूदनाय नमः त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ हृषीकेशाय नमः ॐ पद्मनाभाय नमः दामोदराय नमः